श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः अथ षष्ठोऽध्यायः. ஆறாவது அத்தியாயம் விராட் ஷரீரத்தின் உற்பத்தி. ऋषिरुवाच इति तासां स्वशक्तीनां सतीनामसमेत्य सः प्रसुप्तलोकतन्त्राणां निशाम्य गतिमीश्वरः कालसंज्ञां तदा देवीं विप्रच्छक्तिमुरुक्रमः त्रयोविंशतितत्त्वानां गणं युगपदाविशत्. सोऽनुप्रविष्टो भगवान् चेष्टारूपेण तं गणं भिन्नं संयोजयामास सुप्तं कर्म प्रबोधयन् प्रबुद्धकर्मा दैवेन त्रयोविंशतिको गणः प्रेरितो जनयत्स्वाभिर्मात्राभिरतिपूरुषम् परेण विशता स्वस्मिन् मात्रया विश्वसृग्गणः सुक्षोभान्योन्यमासाद्य यस्मिल्लोकाश्चराचराः हिरण्मयः स पुरुषः सहस्रपरिवत्सरान् आण्डकोश उवासाप्सु सर्वसत्त्वोपबृंहितः स वै विश्वसृजां गर्भो देवकर्मात्मशक्तिमान् विभभाजात्मनात्मानम् एकदा दशधा त्रिधा. एष ह्यशेषसत्त्वानाम् आत्मांशः परमात्मनः आद्योऽवतारो यत्रासौ भूतग्रामो विभाव्यते साध्यात्मः साधिदैवश्च साधिभूत इति त्रिधा विराट् प्राणो दशविध एकधा हृदयेन च स्मरन् विश्वसृजामीशो विज्ञापितम् अधोक्षजः विराजमतपत्स्वेन तेजसैषां विवृत्तये अत तस्याभितप्तस्य कति चायतनानिह निरभिद्यन्त देवानां तानि मे गततः शृणु तस्याग्निरास्यं निर्भिन्नं लोकपालो विशत्पदं वाचा स्वांशेन वक्तव्यं ययासौ प्रतिपद्यते निर्भिन्नं तालुवरुणो लोकपालो विशद्धरेः जिह्वयांशेन चरसं ययासौ प्रतिपद्यते निर्भिन्ने अश्विनौ नासे विष्णोराविशतां पदं घ्राणेनांशेन गन्धस्य प्रतिपत्तिर्यतो भवेत् निर्भिन्ने अक्षिणि त्वष्टा लोकपालो विशद्विभोः चक्षुषांशेन रूपाणां प्रतिपत्तिर्यतो भवेत् निर्भिन्नान्यस्य चर्माणि लोकपालो नीलो विशत् प्राणेनांशेन संस्पर्शं येनासौ प्रतिपद्यते कर्णावस्य विनिर्भिन्नौ धिष्ण्यं स्वं विविशुर्दिशः श्रोत्रेणांशेन शब्दस्य सिद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्नां विविशुर्धिष्ण्यमोषधीः अंशेन रोमभिः कण्डूं यैरसौ प्रतिपद्यते। मेढ्रं दस्य विनिर्भिन्नं त्वधिष्ण्यं क उपाविशत्। रेतसांशेन येनासौ आनन्दं प्रतिपद्यते। गुतं पुंसो विनिर्भिन्नं मित्रो लोकेश आविशत्। पायुनांशेन येनासौ विसर्गं प्रतिपद्यते। हस्तावस्य विनिर्भिन्नाविन्द्रस्वर्पतिराविशत्। वार्तयांशेन पुरुषो यया वृत्तिं प्रपद्यते। पादावस्य विनिर्भिन्नौ लोकेशो विष्णुराविशत्। गत्या स्वांशेन पुरुषो यया प्राप्यं प्रपद्यते। भुक्तिं चास्य विनिर्भिन्नां वागीशोऽधिष्ण्यमाविशत्। बोधेनांशेन बोद्धव्यं प्रतिपत्तिर्यतो भवेत्। हृदयं चास्य निर्भिन्नं चन्द्रमाधिष्ण्यमाविशत्। मनसांशेन येनासौ विक्रियां प्रतिपद्यते। आत्मानं चास्य निर्भिन्नम् अभिमानो विशत्पदं। कर्मणांशेन येनासौ कर्तव्यं प्रतिपद्यते। सत्त्वं चास्य विनिर्भिन्नं महाधिष्ण्यमुपाविशत्। चित्तेनांशेन येनासौ विज्ञानं प्रतिपद्यते। शीर्ष्णोऽस्य द्यौर्धरापद्भ्यां खं नाभेरुदपद्यत। गुणानां वृत्तयो येषु प्रतीयन्ते सुरादयः। आत्यन्तिकेन सत्त्वेन दिवं देवाः प्रपेदिरे। धरां रजस्वभावेन पनयो ये च ताननो। तार्तीयेन स्वभावेन भगवान्नाभिमाश्रिताः। उभयोरन्तरं व्योम ये रुद्रपार्षतां गणाः। मुखतो वर्तत ब्रह्म पुरुषस्य कुरुद्वः। यस्तून्मुखद्वात् वर्णानां मुख्यो भूद्ब्राह्मणो गुरुः। बाहुभ्यो वर्तत क्षत्रं क्षत्रियस्ततनुव्रतः। यो जातस्त्रायते वर्णात् पौरुषः कण्टकक्षतात्। विशो वर्तन्त तस्योर्वोर्लोकवृत्तिकरीर्विभोः। वैश्यस्तद् उद्भवो वार्तां ऋणां यः समवर्तयत्। पद्भ्यां भगवतो जज्ञे शुश्रूषा धर्मसिद्धये। तस्यां जातः पुरा शूद्रो यद्वृत्त्या तुष्यते हरिः। एते वर्णा स्वधर्मेण यजन्ति स्वगुरुं हरिं। श्रद्धयात्मविशुद्ध्यर्थं यज्जाताः सह वृत्तिभिः। एतत् क्षत्तर्भगवतो दैवकर्मात्मरूपिणः। कश्रद्दद्यात् उपाकर्तुं योगमायाबलोदयम्। अथापि कीर्तयाम्यङ्ग यथा मति यथा श्रुतं। कीर्तिं हरे स्वां सत्कर्तुं गिरमन्याभिदासतीम्। एकान्तलाभं वचसोऽनुपुंसां शुश्लोकमौलेर्गुणवादमाहुः। श्रुतेश्च विद्वद्भिरुपाकृतायां कथासुधायाम् उपसम्प्रयोगम्। आत्मनो वसितो वत्स महिमा कविनादिना संवत्सरसहस्रान्ते धिया योगविपक्वया। अतो भगवतो माया मायिनामपि मोहिनी यत्स्वयं चात्मवत्मात्मा न वेद किमुतापरे। यतो प्राप्य न्यवर्तन्त वाचश्च मनसा सह अहं चान्य इमे देवास्तस्मै भगवते नमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षष्ठोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।